श्रीगणेशाय नमः। अथादित्यहृदयं शतानीकुवाच कथमादित्यमुद्यन्तमुपतिष्ठेद्विजोत्तमः एतन्मे ब्रूहि विप्रेन्द्र प्रपद्ये शरणं तव। सुमन्तुरुवाच इदमेव पुरा पृष्टः शङ्खचक्रगदाधरः प्रणम्य शिरसा देवम् अर्जुनेन महात्मना। कुरुक्षेत्रे महाराज प्रवृत्ते भारते रणे कृष्णनाथं समासाद्य प्रार्थयित्वा ब्रवीदिदम्। अर्जुनोवाच ज्ञानं च धर्मशास्त्राणां गुह्याद्गुह्यतरं तथा मम कृष्ण परिज्ञातं वाङ्मयं सचराचरम्। सूर्यस्तुतिमयं न्यासं वक्तुमर्हसि माधव भक्त्या पृच्छामि देवेश कथयस्व प्रसादतः। सूर्यभक्तिं करिष्यामि कथं सूर्यं प्रपूजयेत् तदहं श्रोतुमिच्छामि त्वत्प्रसादेन यादव। श्रीभगवानुवाच रुद्रादिदैवतैः सर्वैः पृष्टेन कथितं मया वक्ष्येऽहं सूर्यविन्यासं शृणु पाण्डव यत्नतः। अस्माकं यत्त्वया पृष्टम् एकचित्तो भवार्जुन तदहं सम्प्रवक्ष्यामि आदिमध्यावसानकम्। अर्जुनोवाच नारायणासुरश्रेष्ठ पृच्छामि त्वां महायशः कथमादित्यमुद्यन्तमुपतिष्ठेत् सनातनम्। श्रीभगवानुवाच साधु पार्थ महाबाहो बुद्धिमानसि पाण्डव यन्मां पृच्छस्युपस्थानं तत्पवित्रं विभावसो। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् सर्वरोगप्रशमनम् आयुर्वर्धनमुत्तमम्। अमित्रदमनं पार्थ संग्रामे जयवर्धनम् वर्धनं धनपुत्राणामादित्य हृदयं शृणु। यच्छ्रुत्वा सर्वपापेभ्यो मुच्यते नात्र संशयः। त्रिषु लोकेषु विख्यातं निःश्रेयस्करं परम्। देवदेवं नमस्कृत्य प्रातरुत्थाय चार्जुन विघ्नान्यनेकरूपाणि नश्यन्ति स्मरणादपि। तस्मात् सर्वप्रयत्नेन सूर्यमावाहयेत् सदा आदित्य हृदयं नित्यं जाप्यं तच्छृणु पाण्डव। यज्जपान्मुच्यते जन्तुर्दारिद्र्यादाशु दुस्तरात् लभते च महासिद्धिं कुष्ठव्याधिविनाशिनीम्। अस्मिन् मन्त्रे ऋषिश्छन्दो देवता शक्तिरेव च सर्वमेव महाबाहो कथयामि तवाग्रतः। मया ते गोपितं न्यासं सर्वशास्त्रप्रबोधितं
अथ ते कथयिष्यामि उत्तमं मन्त्रमेव च। ॐ अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्रीकृष्ण ऋषिः श्रीसूर्यात्मा त्रिभुवनेश्वरो देवता अनुष्टुप् छन्दः हरितहयरथं दिवाकरं घृणिरिति बीजम्। ॐ नमो भगवते जितवैश्वानर जातवेदसे इति शक्तिः। ॐ नमो भगवते आदित्याय नमः इति कीलम्। ॐ अग्निगर्भदेवता इति मन्त्रः। ॐ नमो भगवते तुभ्यमादित्याय नमो नमः। श्रीसूर्यनारायण प्रीत्यर्थं जपे विनियोगः। अथ न्यासः। ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ ह्रां हृदयाय नमः। ॐ ह्रीं शिरसे स्वाहा। ॐ ह्रूं शिखाय वषट्। ॐ ह्रैं कवचाय हुं। ॐ ह्रौं नेत्रत्रयाय वौषट्। ॐ ह्रः अस्त्राय फट्। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः इति दिग्बन्धः। अथ ध्यानम्। भास्वद्रत्नाढ्यमौलिः स्फुरदधररुचा रञ्जितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशग्रहपतिशिखरे भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। पूर्वमष्टदलं पद्मं प्रणवादिप्रतिष्ठितं मायाबीजं दलाष्टाग्रे यन्त्रमुद्धारयेदिति आदित्यं भास्करं भानुं रविं सूर्यं दिवाकरं मार्तण्डं तपनं चेति दलेष्वस्तसु योजयेत् दीप्ता सूक्ष्मा जया भद्रा विभूतिर्विमला तथा अमोघा विद्युता चेति मध्ये श्रीः सर्वतोमुखी सर्वज्ञः सर्वगश्चैव सर्वकारणदेवता
सर्वेशं सर्वहृदयं नमामि सर्वसाक्षिणम् सर्वात्मा सर्वकर्ता च सृष्टिजीवनपालकः हितः स्वर्गापवर्गश्च भास्करेश नमोस्तुते इति प्रार्थना। नमो नमस्तेस्तु सदा विभावसो सर्वात्मने सप्तहयाय भानवे अनन्तशक्तिर्मणिभूषणेन ददस्व भुक्तिं मम मुक्तिमव्ययाम्। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविन्यसे विन्यसेन्नेत्रयोः सूर्यं कर्णयोश्च दिवाकरम् नासिकायां न्यसेद्भानुं मुखे वै भास्करं न्यसेत् पर्जन्यं मोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयो नितग्मतेजसम् बाह्वोस्तु पूखणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् उदरे तु यमं विद्यादादित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वोस्तु विन्यसेत् जान्वोस्तु गोपतिं न्यस्य सवितारं जङ्घयोः पादयोश्च विवस्वन्तं गुल्फयोश्च दिवाकरम् बाह्यतस्तु तमोध्वंस भगमभ्यन्तरे न्यसेत् सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगन्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः इमं भक्त्या नसेत् पार्थ स याति परमां गतिम् कामक्रोधकृतात् पापान् मुच्यते नात्र संशयः सर्पादपि भयं नैव संग्रामेषु पतिष्वपि रिपुसङ्घट्टकालेषु तथा चोरसमागमे त्रिसन्ध्यं जपतो न्यास महापातकनाशनम् विस्फोटक समुत्पन्न तीव्रज्वरसमुद्भवम् शिरोरोगं नेत्ररोगं सर्वव्याधिविनाशनम् कुष्ठव्याधिस्तथा दद्रुरोगाश्च विविधाश्च ये जपमानस्य नश्यन्ति शृणु भक्त्या तदर्जुन आदित्यो मन्त्रसंयुक्त आदित्यो भुवनेश्वरः आदित्यान्नाकरो देवो ह्यादित्यः परमेश्वरः आदित्यम् अर्चयेत् ब्रह्मा शिवादित्यमर्चयेत् यदादित्यमयं तेजो मम तेजस्तदर्जुन आदित्यं मन्त्रसंयुक्तम् आदित्यं भुवनेश्वरम् आदित्यं ये प्रपश्यन्ति मां पश्यन्ति न संशयः
त्रिसन्ध्यम् अर्चयेत् सूर्यं स्मरेत् भक्त्या तु यो नरः न स पश्यति दारिद्र्यं जन्म जन्मनि चार्जुन। एतत्ते कथितं पार्थ आदित्य हृदयं मया शृण्वन्मुक्तश्च पापेभ्यः सूर्यलोके महीयते। नमो भगवते तुभ्यमादित्याय नमो नमः। आदित्यः सविता सूर्यः खगः पूखा गभस्तिमान्। सुवर्णः स्फटिको भानुः स्फुरितो विश्वतापनः। रविर्विश्वो महातेजाः सुवर्णः सुप्रबोधकः। हिरण्यगर्भस्त्रिशिरास्तपनो भास्करो रविः। मार्तण्डो गोपतिः श्रीमान् कृतज्ञश्च प्रतापवान्। तमिस्रः भगो हंसो नासत्यश्च तमोनुगः। शुद्धो विरोचनः केशी सहस्रांशुर्महाप्रभुः। विवस्वान् पूखणो मृत्युर्मिहिरो जामदन्यजित्। धर्मरश्मिः पतङ्गश्च शरण्यो मित्रहातपः। दुर्विज्ञेयगतिः शूरस्तेजो रश्मिर्महायशाः। शम्भुश्चित्राङ्गदः सौम्यो हव्यकव्यप्रदायकः। अंशुमानुत्तमो देव ऋग्यजुः साम एव च। हरिदश्वस्तमोदारः सप्तसप्तिर्मरीचिमान्। अग्निगर्भोद्धृतेः पुत्रः शम्भुस्तिमिरनाशनः। पूखा विश्वम्भरो मित्रः सुवर्णः सुप्रतापवान्। आतपी मण्डली भास्वांस्तपनः सर्वतापनः। कृतविश्वो महातेजः सर्वरत्नमयोद्भवः। अक्षरश्च अक्षरश्चैव प्रभाकरविभाकरौ। चन्द्रश्चन्द्राङ्गदः सौम्यो हव्यकव्यप्रदायकः। अंगारको गदो गस्ती रक्तांगश्चांगवर्धनः। बुधो बुद्धासनो बुद्धिर्बुद्धात्मबुद्धिवर्धनः। बृहद्भानुर्बृहद्भासो बृहद्धामा बृहस्पतिः। शुक्लस्त्वं शुक्लरेतास्त्वं शुक्लांगः शुक्लभूषणः। शनिमान् शनिरूपस्त्वं शनैर्गच्छसि सर्वदा। अनादिरादिरादित्यस्तेजो राशिर्महातपाः। अनादिरादिरूपस्त्वमादित्यो दिक्पतिर्यमः। भानुमान् भानुरूपस्त्वं स्वर्भानुर्भानुदीतिमान्। धूम्रकेतुर्महाकेतुः सर्वकेतुरनुत्तमः। तिमिरावरणः शम्भुः स्त्रस्त
पुरस्तामार्तण्ड एव च। नमः पूर्वाय गिरये पश्चिमाय नमो नमः। नमोत्तराय गिरये दक्षिणाय नमो नमः। नमो नमः सहस्रांशो ह्यादित्याय नमो नमः। नमः पद्मप्रबोधाय नमस्ते द्वादशात्मने। नमो विश्वप्रबोधाय नमो भ्राजिष्णुजिष्णवे। ज्योतिषे च नमस्तुभ्यं ज्ञानाकार्य नमो नमः। प्रदीप्ताय प्रगल्भाय युगान्ताय नमो नमः। नमस्ते होत्रिपतये पृथिवीपतये नमः। नमोऽङ्कार वषट्कार सर्वयज्ञ नमोऽस्तु ते। ऋग्वेदाय यजुर्वेद सामवेद नमोऽस्तु ते। नमो हाटकवर्णाय भास्कराय नमो नमः। जयाय जयभद्राय हरिदश्वाय ते नमः। दिव्याय दिव्यरूपाय ग्रहाणां पतये नमः। नमस्ते शुचये नित्यं नमः कुरुकुलात्मनम्। नमस्त्रैलोक्यनाथाय भूतानां पतये नमः। नमः कैवल्यनाथाय नमस्ते दिव्यचक्षुषे। त्वं ज्योतिस्त्वं द्युतिर्ब्रह्मा त्वं विष्णुस्त्वं प्रजापतिः। त्वमेव रुद्रो रुद्रात्मा वायुरग्निस्त्वमेव च। योजनानां सहस्रे द्वे शते द्वे द्वे च योजने। एकेन निमिषार्धेन क्रममाण नमोऽस्तु ते। नवयोजनलक्षाणि सहस्रद्विशतानि च। यावद्धटि प्रमाणेन क्रममाण नमोऽस्तु ते। अग्रतश्च नमस्तुभ्यं पृष्ठतश्च सदा नमः। पार्श्वतश्च नमस्तुभ्यं नमस्ते चास्तु सर्वदा। नमः सुरारिहन्त्रे च सोमसूर्याग्निचक्षुषे। नमो दिव्याय व्योमाय सर्वतन्त्रमयाय च। नमो वेदान्तवैद्याय सर्वकर्मादिसाक्षिणे। नमो हरितवर्णाय सुवर्णाय नमो नमः। अरुणो माघमासे तु सूर्यो वै फाल्गुने तथा। चैत्रमासे तु वेदांगो भानुर्वैशाखतापनः। ज्येष्ठमासे तपेदिन्द्र आषाढे तपते रविः। गभस्तिः श्रावणे मासि यमो भाद्रपदे तथा। इषे सुवर्णरेताश्च कार्तिके च दिवाकरः। मार्गशीर्षे तपेन्मित्रः पौषे विष्णुः सनातनः। पुरुषस्त्वधिके मासि
मासाधिक्ये तु कल्पयेत्। इत्येते द्वादशादित्याः काश्यपेयाः प्रकीर्तिताः। उग्ररूपा महात्मानस्तपन्ते विश्वरूपिणः। धर्मार्थकाममोक्षाणां प्रस्फुटा हेतवो नृप। सर्वपापहरं चैवं मादित्यं सम्प्रपूजयेत्। एकधा दशधा चैव शतधा च सहस्रधा। तपन्ते विश्वरूपेण सृजन्ति संहरन्ति च। एष विष्णुः शिवश्चैव ब्रह्मा चैव प्रजापतिः। महेन्द्रश्चैव कालश्च यमो वरुण एव च। नक्षत्रग्रहताराणाम् अधिपो विश्वतापनः। वायुरग्निर्धनाध्यक्षो भूतकर्ता स्वयं प्रभुः। एष देवो हि देवानां सर्वमाप्यायते जगत्। एष कर्ता हि भूतानां संहर्ता रक्षकस्तथा। एष लोकानुलोकाश्च सप्तद्वीपाश्च सागराः। एष पातालसप्तस्था दैत्यदानवराक्षसाः। एष धाता विधाता च बीजं क्षेत्रं प्रजापतिः। एष एव प्रजा नित्यं संवर्धयति रश्मिभिः। एष यज्ञः स्वधा स्वहा ह्रीः श्रीश्च पुरुषोत्तमः। एष भूतात्मको देवः सूक्ष्मो व्यक्तः सनातनः। ईश्वरः सर्वभूतानां परमेष्ठी प्रजापतिः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्म मृत्यु जरा व्याधि संसार भयनाशनः। दारिद्र्यवसनध्वंसी श्रीमान् देवो दिवाकरः। कीर्तनीयो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमान् लोकचक्षुर्ग्रहेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मण्यः सर्वदेव नमस्कृतः। आयुरारोग्यमैश्वर्यं नरानार्यश्च मन्दिरे। यस्य प्रसादात् सन्तुष्टिरादित्य हृदयं जपेत्। इत्येनैर्नामभिः पार्थ आदित्यं स्तौति नित्यशः। प्रातरुत्थाय कौन्तेय तस्य रोगभयं नहि। पातकान्मुच्यते पार्थ व्याधिभ्यश्च न संशयः। एकसन्ध्यं द्विसन्ध्यं वा सर्वपापैः प्रमुच्यते।
त्रिसन्ध्यं जपमानस्तु पश्येश्च परमं पदम् यदह्नात् कुरुते पापं तदह्नात् प्रतिमुच्यते यद्रात्रायात् कुरुते पापं तद्रात्रायात् प्रतिमुच्यते दद्रुस्फोटककुष्ठानि मण्डलानि विशोचिका सर्वव्याधिमहारोग भूतबाधास्तथैव च डाकिनी शाकिनी चैव महारोगं भयं कुतः ये चान्ये दुष्टगेगाश्च ज्वारातिसारकादयः जपमानस्य नश्यन्ति जीवेच्च शरदां शतम् संवत्सरेण मरणं यदा तस्य ध्रुवं भवेत् अशीर्षां पश्यति छायाम् अहोरात्रं धनञ्जय यस्त्विदं पठते भक्त्या भानोर्वारे महात्मनः प्रातः स्नाने कृते पार्थ एकाग्रकृतमानसः सुवर्णचक्षुर्भवति न चान्धस्तु प्रजायते पुत्रवान् धनसम्पन्नो जायते चारुजः सुखी सर्वसिद्धिमवाप्नोति सर्वत्र विजयी भवेत् आदित्य हृदयं पुण्यं सूर्यनाम विभूषितम् श्रुत्वा च निखिलं पार्थ सर्वपापैः प्रमुच्यते अतः परतरं नास्ति सिद्धिकामस्य पाण्डव एतज्जपस्व कौन्तेय येन श्रेयो ह्यवाप्स्यसि आदित्य हृदयं नित्यं यः पठेत् सुसमाहितः भ्रूणः मुच्यते पापात् कृतघ्नो ब्रह्मघातकः गोघ्नः सुरापो दुर्भोजी दुष्प्रतिग्रहकारकः पातकानि च सर्वाणि दहत्येव न संशयः य इदं शृणुयान्नित्य जपेद्वापि समाहितः सर्वपापविशुद्धात्मा सूर्यलोके महीयते अपुत्रो लभते पुत्रान् निर्धनो धनमाप्नुयात् कुरोगी मुच्यते रोगात् भक्त्या यः पठते सदा यस्त्वादित्यदिने पार्थ नाभिमात्रजले स्थितः उदयाचलमारूढं भास्करं प्रणतः स्थितः जपते मानवो भक्त्या शृणुयाद्वापि भक्तितः स याति परमं स्थानं यत्र देवो दिवाकरः अमित्रदमनं पार्थ यदा कर्तुं समारभेत् तदा प्रतिकृतिं कृत्वा शत्रोश्चरणपांसुभिः आक्रम्य वामपादेन ह्यादित्य हृदयं जपेत् एतन्मन्त्रं समाहूय सर्वसिद्धिकरं परम् ॐ ह्रीं हिमालीढं स्वाहा
ॐ ह्रीं नीलीढं स्वाहा। ॐ ह्रीं मालीढं स्वाहा इति मन्त्रः। त्रिभिश्च रोगी भवति ज्वरी भवति पञ्चभिः। जपैस्तु सप्तभिः पार्थ राक्षसीं तनुमाविशेत्। राक्षससेनाभिभूतस्य विकारान् शृणु पाण्डव। गीयते नृत्यते नग्न आस्फोटयति धावति। शिवारुतं च कुरुते हसते क्रन्दते पुनः। एवं सम्पीड्यते पार्थ यद्यपि स्यान्महेश्वरः। किं पुनर्मानुषः कश्चित् शौचाचारविवर्जितः। पीडितस्य न सन्देहो ज्वरो भवति दारुणः। यदाचानुग्रहं तस्य कर्तुमिच्छेच्छुभङ्करं। तदा सलिलमादाय जपेन्मन्त्रमिमं बुधः। नमो भगवते तुभ्यं आदित्याय नमो नमः। जयाय जयभद्राय हरिदश्वाय ते नमः। स्नापयेत्तेन मन्त्रेण शुभं भवति नान्यथा। अन्यथा च भवेद्दोषो नश्यते नात्र संशयः। अतस्ते निखिलः प्रोक्तः पूजां चैव निबोध मे। उपलिप्ते शुचौ देशे नियतो वाग्यताः शुचिः। वृत्तं वा चतुरस्रं वा लिप्तभूमौ लिखेच्छचि। त्रिधा तत्र लिखेत् पद्मम् अष्टपत्रं सकर्णिकम्। अष्टपत्रं लिखेत् पद्मं लिप्तगोमयमण्डले। पूर्वपत्रे लिखेत् सूर्यम् आग्नेयां तु रविन्यसेत्। याम्यायां च विवस्वन्तं नैऋत्यां तु भगं न्यसेत्। प्रतीच्यां वरुणं विद्यात् वायव्यां मित्रमेव च। आदित्यम् उत्तरे पत्रे ईशान्यां मित्रमेव च। मध्ये तु भास्करं विद्यात् क्रमेणैवं समर्चयेत्। अतः परतरं नास्ति सिद्धिकामस्य पाण्डव। महातेजः समुद्यतं प्रणमेत् स कृताञ्जलिः। सकेसराणि पद्मानि करवीराणि चार्जुन। तिलतण्डुलयुक्तानि कुशगन्धोदकानि च। रक्तचन्दनमिश्राणि कृत्वा वै ताम्रभाजने। धृत्वा शिरसि तत्पात्रं जानुभ्यां धरणिं स्पृशेत्। मन्त्रपूतं गुडाकेशः चार्घ्यं दद्यात् गभस्तये। सायुधं सरथं चैव सूर्यमावाहयाम्यहम्। स्वागतो भव सुप्रतिष्ठितो भव सन्निधौ भव
सन्निहितो भव सम्मुखो भव इति पञ्चमुद्रा स्फुटयित्वार्हयेत् सूर्यं भुक्तिं मुक्तिं लभेन्नरः। ॐ श्रीं विद्या किलिकिलिकटकेष्ट सर्वार्थसाधनाय स्वाहा। ॐ श्रीं ह्रीं ह्रूं हंसः सूर्याय नमः स्वाहा। ॐ श्रीं ह्रां ह्रीं ह्रूं ह्रः सूर्यमूर्तये स्वाहा। ॐ श्रीं ह्रीं खं खः लोकाय सूर्यमूर्तये स्वाहा। ॐ ह्रूं मार्तण्डाय स्वाहा। नमोऽस्तु सूर्याय सहस्रभानवे नमोऽस्तु वैश्वानरजातवेदसे त्वमेव चार्घ्यं प्रतिगृह्ण देव देवाधिदेवाय नमो नमस्ते। नमो भगवते तुभ्यं नमस्ते जातवेदसे दत्तमर्घ्यं मया भानो त्वं गृहाण नमोऽस्तु ते। एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पय मां देव गृहाणार्घ्यं नमोऽस्तु ते। नमो भगवते तुभ्यं नमस्ते जातवेदसे ममेदमर्घ्यं गृह्णत्वं देवदेव नमोऽस्तु ते। सर्वदेवाधिदेवाय आधिव्याधिविनाशिने इदं गृहाण मे देव सर्वव्याधिर्विनश्यतु। नमः सूर्याय शान्ताय सर्वरोगविनाशिने ममेप्सितं फलं दत्त्वा प्रसीद परमेश्वर। ॐ नमो भगवते सूर्याय स्वाहा। ॐ शिवाय स्वाहा। ॐ सर्वात्मने सूर्याय नमः स्वाहा। ॐ अक्षय्यतेजसे नमः स्वाहा। सर्वसङ्कटदारिद्र्यं शत्रुं नाशय नाशय सर्वलोकेषु विश्वात्मन् सर्वात्मन् सर्वदर्शक। नमो भगवते सूर्य कुष्ठरोगान् विखण्डय आयुरारोग्यमैश्वर्यं देहि देव नमोऽस्तु ते। नमो भगवते तुभ्यमादित्याय नमो नमः। ॐ अक्षय्यतेजसे नमः।
ॐ सूर्याय नमः। ॐ विश्वमूर्तये नमः। आदित्यं च शिवं विद्यात् शिवमादित्यरूपिणम् उभयोरन्तरं नास्ति आदित्यस्य शिवस्य च। एतदिच्छाम्यहं श्रोतुं पुरुषो वै दिवाकरः। उदये ब्राह्मणो रूपं मध्याह्ने तु महेश्वरः। अस्तमाने स्वयं विष्णुस्त्रिमूर्तिश्च दिवाकरः। नमो भगवते तुभ्यं विष्णवे प्रभविष्णवे। ममेदमर्घ्यं प्रतिगृह्ण देव देवाधिदेवाय नमो नमस्ते। श्रीसूर्यनारायणाय साङ्गाय सपरिवाराय इदमर्घ्यं समर्पयामि। हिमघ्नाय तमोघ्नाय रक्षोघ्नाय च ते नमः। कृतघ्नाय सत्याय तस्मै सूर्यात्मने नमः। जयो जयश्च विजयो जितप्राणो जितश्रमः। मनोजवो जितक्रोधो वाजिनः सप्तकीर्तिताः। हरितहयरथं दिवाकरं कनकमयाम्बुजरेणुपिञ्जरम् प्रतिदिनं मुदये नवं शरणमुपैमि हिरण्यरेतसं। न कङ्व्यालाः प्रबाधन्ते न व्याधिभ्यो भयं भवेत्। न नागेभ्यो भयं चैव न च भूतभयं क्वचित्। अग्निशत्रुभयं नास्ति पार्थिवेभ्यस्तथैव च। दुर्गतिं तरते घोरान् प्रजां च लभते पशुं। सिद्धिकामो लभेत् सिद्धिं कन्याकामस्तु कन्यकाम्। एतत् पठेत् स कौन्तेय भक्तियुक्तेन चेतसा। अश्वमेधसहस्रस्य वाजपेयशतस्य च कन्याकोटिसहस्रस्य दत्तस्य फलमाप्नुयात्। इदमादित्यहृदयं यो धीते सततं नरः। सर्वपापविशुद्धात्मा सूर्यलोके महीयते। नास्त्यादित्यसमो देवो नास्त्यादित्यसमागतिः। प्रत्यक्षो भगवन् विष्णुर्येन विश्वं प्रतिष्ठितम्। नवतिर्योजनं लक्षं सहस्राणि शतानि च। यावद्घटिप्रमाणेन तावच्चरति भास्करः। गवांशतसहस्रस्य सम्यग् दत्तस्य यत्फलम् तत्फलं लभते विद्वान् शान्तात्मा स्तौति यो रविम्। यो धीते सूर्यहृदयं सकलं सफलं भवेत्। अस्तानां ब्राह्मणानां च लेखयित्वा समर्पयेत्। ब्रह्मलोके ऋषीणां च जायते मानुषोऽपि वा। जातिस्मरत्वमाप्नोति
शुद्धात्मा नात्र संशयः अजाय लोकत्रयपावनाय भूतात्मने गोपतये वृषाय सूर्याय सर्वप्रलयान्तकाय नमो महाकारुणिकोत्तमाय विवस्वते ज्ञानमृदन्तरात्मने जगत्प्रदीपाय जगद्हितैषिणे स्वयंभुवे दीप्तसहस्रचक्षुषे सुरोत्तमायामिततेजसे नमः सुरैरनैकैः परिसेविताय हिरण्यगर्भाय हिरण्मयाय महात्मने मोक्षपदाय नित्यं नमोऽस्तु ते वासरकारणाय आदित्यश्चार्चितो देव आदित्यः परमं पदम् आदित्यो मातृको भूत्वा आदित्यो वाङ्मय जगत् आदित्यं पश्यते भक्त्या मां पश्यति ध्रुवं नरः नादित्यं पश्यते भक्त्या न स पश्यति मां नरः त्रिगुणं च त्रितत्त्वं च त्रयो देवास्त्रयोऽग्नयः त्रयाणां च त्रिमूर्तेस्त्वं तुरीयस्त्वं नमोऽस्तु ते नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शङ्करात्मने यस्योदये नेह जगत्प्रबुध्यते प्रवर्तते चाखिलकर्मसिद्ध्ये ब्रह्मेन्द्रनारायणरुद्रवन्दितः स नः सदा यच्छतु मङ्गलं रविः नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः यन्मण्डलं दीतिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुः सामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदो वदन्ति
गायन्ति यच्चारणसिद्धसङ्घा यद्योगिनो योगजुषां च सङ्घा पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वजनेषु पूजितं ज्योतिश्च कुर्यादिह मर्त्यलोके यत्कालकालादिमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहारं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं विश्वसृजां प्रसिद्धम् उत्पत्तिरक्षां प्रलयप्रगल्भम् यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वगतस्य विष्णोरात्मा परं धाम विशुद्धतत्त्वम् सूक्ष्मान्तरैर्योगपथानुगम्यम् पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथातु गम्यम् तत्सर्ववेदं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यम् मण्डलाष्टमिदं पुण्यं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुर्धृतशङ्खचक्रः सशङ्खचक्रं रविमण्डले स्थितं कुशेशयाक्रान्तमनन्तमच्युतं भजामि बुद्ध्या तपनीयमूर्तिं सुरोत्तमं चित्रविभूषणोज्ज्वलम् एवं ब्रह्मादयो देवा ऋषयश्च तपोधनाः कीर्तयन्ति सुरश्रेष्ठं देवं नारायणं विभुव वेदवेदाङ्गशरीरं दिव्यदीप्तिकरं परं रक्षोष्णं रक्तवर्णं च सृष्टिसंहारकारकम् एकचक्रो रथो यस्य दिव्यः कनकभूषितः स मे भवतु सुप्रीतः पद्महस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः
सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकम् एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्ननाशनं चैव सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवम् सर्वतीर्थप्रदं चैव सर्वकामप्रवर्धनम् यः पठेत मातरुत्थाय भक्त्या नित्यमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च अग्निमीडे नमस्तुभ्यं ईशे त्वोर्जे स्वरूपिणे अग्र आयाहि पीतस्त्वं नमस्ते ज्योतिषाङ्पते शन्नो देवि नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते पञ्चमायोपवेदाय नमस्तुभ्यं नमो नमः पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजः स्यात् सदा रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्म जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते उदयगिरिमुपेतं भास्करं पद्महस्तं निखिलभुवननेत्रं रत्नं रत्नोपमेयम् तिमिरकरीमृगेन्द्रं बोधकं पद्मिनीनां सुरवरं हि वन्दे सुन्दरं विश्ववन्द्यम् इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे आदित्यहृदयस्तोत्रम् सम्पूर्णम्। ॐ